ओम श्री गणेशाय नमः। श्री पितृदेवताभ्यो नमः। अर्चितानां मूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यायिनीनां दिव्यचक्षुषाम् इंद्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्याहं सर्वान् पितॄनप्युद्दधावपि नक्षत्राणां ग्रहाणां च व्याव्योऽग्रे नरभसस्तथा द्यावा पृथिव्योच्चैस्तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रस्यां सर्वलोकनमस्कर्तान् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैवान्यान् नमस्यामि पितॄन्नहम् अग्रिमेषोमयं विश्वं यत एतदशेषतः ये तु तेजासि ये चेते सोमसूर्याग्रमूर्तयः जगत्स्वरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो लिखिभ्यो योगिभ्यो पितृभ्यो यतमानसः नमो नमस्ते प्रसीदन्तु स्वाहाधभुजः। ओम श्री गणेशाय नमः। श्री पितृदेवताभ्यो नमः। अर्चितानां मूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यायिनीनां दिव्यचक्षुषाम् इंद्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्याहं सर्वान् पितॄनप्युद्दधावपि नक्षत्राणां ग्रहाणां च व्याव्योऽग्रे नरभसस्तथा द्यावा पृथिव्योच्चैस्तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रस्यां
सर्वलोकनमस्कर्तान् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैवान्यान् नमस्यामि पितॄन्नहम् अग्रिमीशोमयं विश्वं यत एतदशेषतः ये तु तेजासि ये चेते सोमसूर्याग्रमूर्तयः जगत्स्वरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो लिखिभ्यो योगिभ्यो पितृभ्यो यतमानसः नमो नमस्ते प्रसीदन्तु स्वाहाधाभुजः। ॐ श्री गणेशाय नमः। श्री पितृदेवताभ्यो नमः। अर्चितानाममूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यायिनीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्याहं सर्वान् पितॄनप्युद्दधावपि नक्षत्राणां ग्रहाणां च व्याव्योऽग्रे नरभसस्तथा ध्यावा पृथिव्योच्चैस्तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रस्यां सर्वलोकनमस्कर्तान् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैवान्यान् नमस्यामि पितॄन्नहम् अग्रिमीशोमयं विश्वं यत एतदशेषतः ये तु तेजासि ये चेते सोमसूर्याग्रमूर्तयः
जगत्स्वरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो लिखिभ्यो योगिभ्यो पितृभ्यो यतमानसः नमो नमस्ते प्रसीदन्तु स्वाहाधभुजः। ॐ श्री गणेशाय नमः। श्री पितृदेवताभ्यो नमः। अर्चितानाममूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यायिनीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्याहं सर्वान् पितॄनप्युद्दधावपि नक्षत्राणां ग्रहाणां च व्याव्योऽग्रे नरभसस्तथा द्यावा पृथिव्योच्चैस्तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रस्यां सर्वलोकनमस्कर्तान् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैवान्यान् नमस्यामि पितॄन्नहम् अग्रिमीशोमयं विश्वं यत एतदशेषतः ये तु तेजासि ये चेते सोमसूर्याग्रमूर्तयः जगत्स्वरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो लिखिभ्यो योगिभ्यो पितृभ्यो यतमानसः नमो नमस्ते प्रसीदन्तु स्वाहाधभुजः। ॐ श्री गणेशाय नमः। श्री पितृदेवताभ्यो नमः। अर्चितानाममूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यायिनीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्याहं सर्वान् पितॄनप्युद्दधावपि नक्षत्राणां
नक्षत्राणां ग्रहाणां च व्याव्योऽग्रे नरभसस्तथा ध्यावा पृथिव्योच्चैस्तदा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रस्यां सर्वलोकनमस्कर्तान् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैवान्यान् नमस्यामि पितॄन्नहम् अग्रिमीशोमयं विश्वं यत एतदशेषतः ये तु तेजासि ये चेते सोमसूर्याग्रमूर्तयः जगत्स्वरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो लिखिभ्यो योगिभ्यो पितृभ्यो यतमानसः नमो नमस्ते प्रसीदन्तु स्वाहाधभुजः। ॐ श्री गणेशाय नमः। श्री पितृदेवताभ्यो नमः। अर्चितानाममूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यायिनीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्याहं सर्वान् पितॄनप्युद्दधावपि नक्षत्राणां ग्रहाणां च व्याव्योऽग्रे नरभसस्तथा ध्यावा पृथिव्योच्चैस्तदा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रस्यां सर्वलोकनमस्कर्तान् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैवान्यान्
नमस्यामि पितरन्नहम् अग्रिमीशोमयं विश्वं यत एतदशेषतः ये तु तेजासि ये चेते सोमसूर्याग्रमूर्तयः जगत्स्वरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो लिखिभ्यो योगिभ्यो पितृभ्यो यतमानसः नमो नमस्ते प्रसीदन्तु स्वाहाधभुजः। ॐ श्री गणेशाय नमः। श्री पितृदेवताभ्यो नमः। अर्चितानाममूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यायिनीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्याहं सर्वान् पितॄनप्युद्दधावपि नक्षत्राणां ग्रहाणां च व्याव्योऽग्रे नरभसस्तथा ध्यावा पृथिव्योच्चैस्तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रस्यां सर्वलोकनमस्कर्तान् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैवान्यान् नमस्यामि पितरन्नहम् अग्रिमीशोमयं विश्वं यत एतदशेषतः ये तु तेजासि ये चेते सोमसूर्याग्रमूर्तयः जगत्स्वरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो लिखिभ्यो योगिभ्यो पितृभ्यो यतमानसः नमो नमस्ते प्रसीदन्तु स्वाहाधभुजः। ॐ श्री गणेशाय नमः। श्री पितृदेवताभ्यो नमः। अर्चितानाममूर्तानां पित्राणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यायिनीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां
तान् नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्याहं सर्वान् पितॄनप्युद्दधावपि। नक्षत्राणां ग्रहाणां च व्याव्योऽग्रे नरभसस्तथा द्यावा पृथिव्योच्चैस्तदा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रस्यां सर्वलोकनमस्कर्तान् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपाश्च तथैवान्यान् नमस्यामि पितॄन्नहम्। अग्रिमीशोमयं विश्वं यत एतदशेषतः ये तु तेजासि ये चेते सोमसूर्याग्रमूर्तयः जगत्स्वरूपणिश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्यो लिखिभ्यो योगिभ्यो पितृभ्यो यतमानसः नमो नमस्ते प्रसीदन्तु स्वाहाधाभुजः। ॐ श्री गणेशाय नमः। श्री पितृदेवताभ्यो नमः। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यायिनीनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्याहं सर्वान् पितॄनप्युद्दधावपि। नक्षत्राणां ग्रहाणां च व्याव्योऽग्रे नरभसस्तथा द्यावा पृथिव्योच्चैस्तदा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रस्यां सर्वलोकनमस्कर्तान् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि
ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपाश्च तथैवान्यान् नमस्यामि पितॄन्नहम् अग्रिमीशोमयं विश्वं यत एतदशेषतः ये तु तेजासि ये चेते सोमसूर्याग्रमूर्तयः जगत्स्वरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो लिखिभ्यो योगिभ्यो पितृभ्यो यतमानसः नमो नमस्ते प्रसीदन्तु स्वाहाधाभुजः।